यान्ती लोहितिमानमभ्रतटिनी धातुच्छटाकर्दमैः। यान्ती लोहितिमानमभ्रतटिनी धातुच्छटाकर्दमैः। भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी। भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी। बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते। बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते। कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते। कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते। यान्ती लोहितिमानमभ्रतटिनी धातुच्छटाकर्दमैः। भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी। बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते। कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते। श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं। श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं। नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम्। नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम्। शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं। शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं। श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं। नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम्। शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं। श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं। त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं। सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। अस्माकं न दुनोति तापमधिकं धूनोति नाप्यान्तरम्। अस्माकं न दुनोति तापमधिकं धूनोति नाप्यान्तरं। ध्वान्तं तत्खलु दुःखिनो वयममी केनेति नो विद्महे। ध्वान्तं तत्खलु दुःखिनो वयममी केनेति नो विद्महे। त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं। सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। अस्माकं न दुनोति तापमधिकं धूनोति नाप्यान्तरं। ध्वान्तं तत्खलु दुःखिनो वयममी केनेति नो विद्महे। नम्रस्य प्रणयप्ररोहकलह छेदाय पादाब्जयोः। नम्रस्य प्रणयप्ररोहकलह। छेदाय पादाब्जयोः। मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते। मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते। बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं। बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं। बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते। बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते। नम्रस्य प्रणयप्ररोहकलह छेदाय पादाब्जयोः। मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते। बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं। बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते। मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी। मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी। भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती। भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती। उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी। उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी। कामाक्षि स्मितमञ्जरी तव कथं कम्भोस्तुलामश्नुते। कामाक्षि स्मितमञ्जरी तव कथं कम्भोस्तुलामश्नुते। मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी। भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती। उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी। कामाक्षि स्मितमञ्जरी तव कथं कम्भोस्तुलामश्नुते। श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं। श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं। पश्यन्तोऽपि निरन्तरं सुविमलं मान्या जगन्मण्डले। पश्यन्तोऽपि निरन्तरं सुविमलं मान्या जगन्मण्डले। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते। मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः। मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः। श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं। पश्यन्तोऽपि निरन्तरं सुविमलं मान्या जगन्मण्डले। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते। मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः। क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च। क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च। श्रीकामाक्षिवलक्ष्मोदयनिधेः किञ्चिद्विधां ब्रूमहे। श्रीकामाक्षिवलक्ष्मोदयनिधेः किञ्चिद्विधां ब्रूमहे। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा। सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं। सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं। क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिवलक्ष्मोदयनिधेः किञ्चिद्विधां ब्रूमहे। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा। सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे। चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे। चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे। कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपटैः। कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपटैः। नित्यं यानि तव स्मितेन्दुमहसा आस्वादमातन्वते। नित्यं यानि तव स्मितेन्दुमहसा आस्वादमातन्वते। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे। चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे। कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपटैः। नित्यं यानि तव स्मितेन्दुमहसा आस्वादमातन्वते। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनयन्। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनयन्। रागव्यञ्जनपेशलोऽपि गिरिजे वैमल्यमुल्लासयन्। रागव्यञ्जनपेशलोऽपि गिरिजे वैमल्यमुल्लासयन्। लीलालापपुरःसरोऽपि सततं वाचम्यमान् प्रीणयन्। लीलालापपुरःसरोऽपि सततं वाचम्यमान् प्रीणयन्। कामाक्षि स्मितरोचिषां तव समुहो लासः कथं वर्ण्यते। कामाक्षि स्मितरोचिषां तव समुहो लासः कथं वर्ण्यते। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनयन्। रागव्यञ्जनपेशलोऽपि गिरिजे वैमल्यमुल्लासयन्। लीलालापपुरःसरोऽपि सततं वाचम्यमान् प्रीणयन्। कामाक्षि स्मितरोचिषां तव समुहो लासः कथं वर्ण्यते। श्रोणी चञ्चलमेखलामुखरितं लीलागतं मन्थरं। श्रोणी चञ्चलमेखलामुखरितं लीलागतं मन्थरं। भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणं। भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणं। यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा। यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा। श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रोणी चञ्चलमेखलामुखरितं लीलागतं मन्थरं। भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी। चन्द्रोऽयं युवराजतं कलयते चेटीधुरं चन्द्रिका चन्द्रोऽयं युवराजतं कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतं कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते। ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्यप्रशान्तिं विना ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षि रोचिष्णुना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षि रोचिष्णुना। सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कूर्यते सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कूर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते। ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षि रोचिष्णुना सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कूर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते। त्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते त्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्यास्मितधीदितेर्विशदिमा नैसर्गिको भासते कामाक्ष्यास्मितधीदितेर्विशदिमा नैसर्गिको भासते। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते। त्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्यास्मितधीदितेर्विशदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः। श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षया। श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षया। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका। गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः। श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षया। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका। गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। हेरम्भे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत्। हेरम्भे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत्। मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत्। मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत्। कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते। कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते। हेरम्भे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत्। मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत्। कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते। संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् विजयसङ्गमं। संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् विजयसङ्गमं। वाणी पद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। वाणी पद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पथ्यौ पशूनां रतिम्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पथ्यौ पशूनां रतिम्। श्रीकामाक्षि तव स्मितामृतरसः यन्तो मयि स्पन्दताम्। श्रीकामाक्षि तव स्मितामृतरसः यन्तो मयि स्पन्दताम्। संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् विजयसङ्गमं। वाणी पद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पथ्यौ पशूनां रतिम्। श्रीकामाक्षि तव स्मितामृतरसः यन्तो मयि स्पन्दताम्। श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्कुरप्रक्रमम्। श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्कुरप्रक्रमम्। नित्यं ह्यप्रकटीकरोति सहजान् उन्निद्रयन्माधुरी। नित्यं ह्यप्रकटीकरोति सहजान् उन्निद्रयन्माधुरी। तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां। तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां। तन्मूर्ध्ना सुरनिम्नगां च कलिकां इन्दोश्च तां निन्दति। तन्मूर्ध्ना सुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति। श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्कुरप्रक्रमं नित्यं ह्यप्रकटीकरोति सहजान् उन्निद्रयन्माधुरी तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्ना सुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकराः ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकराः ये वैशद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः ये वैशद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वता कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वता वाणी गुम्भनडम्बरे च हृदये कीर्तिर्प्ररोहे च मे वाणी गुम्भनडम्बरे च हृदये कीर्तिर्प्ररोहे च मे। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकराः ये वैशद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वता वाणी गुम्भनडम्बरे च हृदये कीर्तिर्प्ररोहे च मे। कामाक्ष्या मृदुलस्मितां शुनिकरा दाक्षान्तके वीक्षणे कामाक्ष्या मृदुलस्मितां शुनिकरा दाक्षान्तके वीक्षणे मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीक्षाङ्कुराः मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीक्षाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। कामाक्ष्या मृदुलस्मितां शुनिकरा दाक्षान्तके वीक्षणे मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुरान् एतानि पूतानि ते जात्या शीतलशीतलानि मधुरान् एतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलान् अल्पस्मितज्योतिषां गाङ्गानीव पयांसि देवि पटलान् अल्पस्मितज्योतिषां। येनः पङ्कपरम्परामलिनितां एकाम्रनाथप्रिये येनः पङ्कपरम्परामलिनितां एकाम्रनाथप्रिये प्रज्ञानात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात् प्रज्ञानात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्। जात्या शीतलशीतलानि मधुरान् एतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलान् अल्पस्मितज्योतिषां। येनः पङ्कपरम्परामलिनितां एकाम्रनाथप्रिये। प्रज्ञानात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्।